संसारभयनाशनः ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुः त्रयीमूर्तिर्दिवाकरः एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः पद्महस्तः परं ज्योतिः परेशाय नमो नमः अण्डयोने कर्मसाक्षिणादित्याय नमो नमः कमलासन देवेश कर्मसाक्षिं नमो नमः धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः सकलेशाय सूर्याय सर्वज्ञाय नमो नमः क्षयापस्मारगुल्मादिव्याधिहन्त्रे नमो नमः सर्वज्वरहरं चैव सर्वरोगनिवारणं